कुर्वेत यत्कार्ये स्यात् पुण्याः एव कुरुते तानि वा एतानि यवनक्षत्राणि यान्येव देवनक्षत्राणि तेषु कुर्वेत यत्कार्ये स्यात् पुण्याः एव कुरुते। ॐ पुण्याहं भवन्तो भवन्तो ॐ पुण्याहं स्वस्तये वायुमुपब्रवामहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः आदित्य उदयनीयः पथ्याये वेतस्वस्त्य प्रयन्ति पथ्यां स्वस्तिमभ्युद्यन्ति स्वस्त्ये वेतः प्रयन्ति स्वस्त्युद्यन्ति स्वस्त्युद्यन्ति। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अष्टौ देवा वसवः सोम्यासः चतस्रो देवी रजरास्रविष्ठाः ते यज्ञं पावन्तु रजसः परस्तातु संवत्सरेण अमृतग्गुस्वस्ते मह्यं सह कुटुम्बाय शुद्धि वृद्धि अभ्युदय कर्मणि महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय आयुष्मते स्वस्ति भवन्तो ब्रुवन्तो आयुष्मते स्वस्ति भोगुस्वस्ति भवन्तो ब्रुवन्तो ओगुस्वस्ति ओगुस्वस्ति ओगुस्वस्ति। वृद्धावस्तोभं सनुयामवाजमानो मन्त्रं सरधे कोपयातं यशो न पक्वं मधुगोष्वन्तरा भूतांशो अश्विनोः काममप्राह सर्वामृद्धे मृद्धुनो यामिति तं वै तेजसैव पुरस्तात्पर्य भवच्छन्दोभिर्मध्यदोऽक्षरैर्परिष्टाद् गायत्र्या सर्वतो द्वादशाहं परिभूया सर्वामृद्धिमाध्वनोत् सर्वामृद्धिमृद्धमति य एवं वेद वृद्ध्या स्वहव्ये नमसोपसद्या मित्रम् एवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदस्य वीराः त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रय इमे लोकाः वृद्ध्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति। वामदक्षिणहस्ताभ्यां दक्षिणोत्तरकलशो युगपद्गृहीत्वा वृद्धिं भवन्तो अब्रुवन्तो वृद्ध्यतां वृद्धिः समृद्धिः कलशं मुखसममुद्धृत्य कर्मणः पुण्याः समृद्धिरस्तु वर्षशतसम्पूर्णमस्तु यजमानस्य गोत्रं ओनमालगोत्राभिवृद्धिरस्तु यजमानस्य वंशం ఏంటి పేరింది गोपनगोयिन वंशाभिवृद्धिरस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु शुभगुं शुभमस्तु पुनरपि गोब्राह्मणेभ्यः शुभं भवतु सर्वसम्पदस्तु इष्टसम्पदस्तु भगवान् वास्तोष्पतिः प्रीयताम्। ऐन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु वा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्तु नीते सह मा पुनातो सोमस्वस्त्या वरुणः समीक्ष्या यमो राजा प्रमुणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु प्राच्यां दिशि देवार्तिजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्ताम् अपवुपस्पृश्य प्रतीक्ष्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीत्यां दिश्याव ओषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम्। एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः श्रीलक्ष्मीनारायण उमामहेश्वर आदित्यादि नवग्रह स्वरूपेभ्यः श्री लक्ष्मीनारायण उमामहेश्वर आदित्यादि नवग्रह देवता प्रीत्यर्थं कर्मणः पुण्याः वाचन मंत्र जप दक्षिणां मानसोत्साह परिमित हिरण्यं तुभ्यमहं संप्रददे न मम वरुणाय नमः यथास्थानं प्रवेशयामि तदंग आदित्यादि नवग्रहाराधनं करिष्ये। प्रथमतः रेवती नक्षत्र आवाहनं करिष्ये। ओम पूषा रेवत्यन्वेति पंथां पुष्टिपते पशुपा भाजबस्त्यो इमानि हव्या प्रयताजुषाणा सुगैर्नो यानैरुपयातां यज्ञं क्षुद्रान् पशून् रक्षतु रेवतीनः गावो नो अश्वागुम् अन्वेतु पूषा
अन्नकुं रक्षन्तो बहुधा विरूपं वाजगुं सरुतां यजमानाय यज्ञं तदश्विना वस्वगिजोपयातां शुभङ्गमिष्ठो सुयमेभिरश्वैः स्वन्नक्षत्रगुं हविषा यजन्तौ मध्वा सम्पृक्तौ यजुषा समक्तौ यौ देवानां भिषजौ हव्यवाहौ विश्वस्य दूतौ विमृतस्य गोपौ तौ नक्षत्रं जुजुषानोपयातां नमोऽश्विभ्यां कृणुमोऽश्वयुभ्याम् अहिर्बुद्धयः प्रथमानयेति श्रेष्ठो देवानामुतमानुषाणां तं ब्राह्मणाः सोमपाः सोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः प्रोष्ठपदास इति यान् वदन्ति ते बुद्धियं परिषद्यग्गुस्सुवन्तः अहिगुं रक्षन्ति नमसोपसद्य अधदेवता प्रत्यधदेवता सहित रेवती नक्षत्र देवतां पूषणमावाहयामि स्थापयामि पूजयामि। ओम सूर्यारिष्टेतु संप्राप्ते सूर्यपूजां च कारयेतु सूर्यध्यानं प्रवक्ष्यामि आत्मपीडोपशान्तये जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन् अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुं तद्रुद्राय प्रचेतसे मीढुष्टमाय तव्यसे वोचेमशन्तमगुं हृदे मध्ये वर्तुलाकारमण्डले ॐ भूर्भुवः सुवः सूर्यग्रहे गच्छ सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्याम्बरधरं रक्तच्छत्र ध्वज रथ पताकादिशोभितं दिव्यरथ समारूढं मेरुं प्रदक्षिणीकुर्वाणं किरीटिनं सुखासीनं पत्नीपुत्र परिवार समेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे मण्टपमध्ये गोधूमधान्यस्योपरि वर्तुलाकारमण्डले अधदेवता प्रत्यधदेवता सहित सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। ओम चंद्रारिष्टेतु संप्राप्ते चंद्रपूजां च कारयेतु चंद्रध्यानं प्रवक्ष्यामि मनः पीडोपशान्तये दधिशंख तुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्। ओम आप्यायस्व समेतुते विश्वदस्तोमवृष्ट्यं भवावाजस्य संगते अप्सु मे सोमो अब्रमीधन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमेभ्यो मन्न। ॐ भूर्भुवः सुवः चन्द्रग्रहे गच्छ चन्द्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरधरं श्वेतच्छत्र ध्वजरथ पताकादिशोभितं दिव्यरथ समारूढं मेरुं प्रदक्षिणीकुर्वाणं किरीटिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य आग्नेय दिग्भागे समचतुरस्राकारमण्डले तण्डुलधान्यस्योपरि अधिदेवता प्रत्यधिदेवता सहित चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि। ओम कुजारिष्टेतु संप्राप्ते कुजपूजां च कारयेतु कुजध्यानं प्रवक्ष्यामि रोगपीडोपशान्तये धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। ओम अग्निर्मूर्धादिवः कगुत्पतिः पृथिव्या अयम् अपागुं रेतागुं सिजिन्वति स्यो न पृथिवी भवानुक्षराणि वेशनि यच्छानः शर्म सप्रधाः क्षेत्रस्य पतिना भयगुं हितेनेव जयामसि गामस्वं पोषयितृवासनो मृडातीदृशे सूर्यग्रहस्य दक्षिणदिग्भागे आढकधान्यस्योपरि त्रिकोणाकारमण्डले अधदेवता प्रत्यधदेवता सहित अंगारकग्रहमावाहयामि स्थापयामि पूजयामि। ओम बुधारिष्टेतु संप्राप्ते बुधपूजां च कारयेतु बुधध्यानं प्रवक्ष्यामि बुद्धिपीडोपशान्तये प्रियङ्गुगुलिकाश्यामं रूपेण प्रतिमं बुधं
सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्ये नमिष्टापूर्ते सगुं सुजेधामगिञ्च पुनः कृण्वग्स्त्वा पितरयुवान मन्वादागुंसे प्रभितन्तु भेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातो स भूमिं विश्वतो भृत्वात्यतिष्ठद्दशाङ्गुलम् सूर्यग्रहस्य ईशान्यदिग्भागे मुद्गधान्यस्योपरि बाणाकारमण्डले अधदेवता प्रत्यधिदेवता सहिता बुधग्रहमावाहयामि स्थापयामि पूजयामि ॐ गुरुवरिष्ठे तु सम्प्राप्ते गुरुपूजाञ्च कारयेतु गुरुध्यानं प्रवक्ष्यामि पुत्रपीडोपशान्तये देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीतयच्छवसर्त प्रजा ततदस्मासु द्रविणं देहि चित्रं ब्रह्मजज्ञानं प्रथमं पुरस्तात् निसीमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्ठा सतश्च योनि मसतश्च विवह इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः सूर्यग्रहस्य उत्तरदिग्भागे चणकधान्यस्योपरि दीर्घचतुरस्राकारमण्डले अधदेवता प्रत्यधिदेवता सहिता बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि शुक्रारिष्टे सम्प्राप्ते शुक्रपूजाञ्च कारयेतु शुक्रध्यानं प्रवक्ष्यामि कलत्रपीडोपशान्तये हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् ॐ शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषरूपे अहनेत्योरिवासे विश्वाहिमाया अवसिस्पधावो भद्राते पूषन्निहरातिरस्तु इन्द्राणी मासु नारिषु सुपत्नी महमश्रवं नह्यस्या अपरञ्चन जरसा मरते पतिः इन्द्रमारुत्वयपाहि सोमं यथा शार्याते अपि वस्तुतस्य तव प्रणीते तव शोरशर्मन्ना विवासन्ति कवयस्सु यज्ञाः सूर्यग्रहस्य प्राग्दिग्भागे पञ्चकोणाकारमण्डले राजमाषधान्यस्योपरि अधदेवता प्रत्यधिदेवता सहिता शुक्रग्रहमावाहयामि स्थापयामि पूजयामि ॐ शन्वरिष्ठे तु सम्प्राप्ते शनिपूजाञ्च कारयेतु शनिध्यानं प्रवक्ष्यामि प्राणपीडोपशान्तये ॐ शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्वरप अपसृधः यमाय सोमगुं सुनुत यमाय जुहुता हविः यमगुं हयज्ञो गच्छत्यग्निदूतो अरङ्कृतः प्रजापतेन त्वदेतान्यन्यो विश्वाजातानि परिता बभूव तत्कामास्ते जुहुमस्तन्नो अस्तु वयद्गुस्याम पतयोरयीणां नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं सूर्यग्रहस्य पश्चिमदिग्भागे तिलधान्यस्योपरि धनुराकारमण्डले अधिदेवता प्रत्यधिदेवता सहिता शनैश्चरग्रहमावाहयामि स्थापयामि पूजयामि राह्वरिष्ठे तु सम्प्राप्ते राहुपूजाञ्च कारयेतु राहुध्यानं प्रवक्ष्यामि चक्षुः पीडोपशान्तये अर्धकायं महावीरं चन्द्रादित्य विमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम् ॐ कयानश्चित्र आभवदोति सदा वृधः सखा कयाशचिष्ठया वृता आयङ्गवः पुष्णिरक्रमे दशरन्मातरं पुनः पितरञ्च प्रयन्सुवः नमो अस्तु सर्पेभ्यो ये च पृथिवीमनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः ॐ भूर्भुवस्सुवः सूर्यग्रहस्य नैऋत्यदिग्भागे शूर्पाकारमण्डले माषधान्यस्योपरि अधिदेवता प्रत्यधिदेवता सहित राहुग्रहमावाहयामि स्थापयामि पूजयामि केत्वरिष्ठे तु सम्प्राप्ते केतुपूजाञ्च कारयेतु केतुध्यानं प्रवक्ष्यामि ज्ञानपीडोपशान्तये फलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् ॐ केतुं प्रणवन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधां
चंद्रं रयं पुरवीरं बृहन्तं चंद्राभिर्गृणते युवस्व ब्रह्मा देवानां पदवेः कवीनां ऋषर्व्यप्राणां महिषो मृगाणां सेनो गृध्राणागुस्वधिर्वनानागुं सोमः पवित्रमध्ये तिरेभन्नो सूर्यग्रहस्य वायव्यदिग्भागे ध्वजाकारमण्डले पुलुत्थधान्यस्योपरि अधिदेवता प्रत्यधिदेवता सहित केतुगणमावाहयामि स्थापयामि पूजयामि आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्यादि नवग्रह